आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते। आयुप्रज्ञाय शोललक्ष्मीः
ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मी श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मिः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय
यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते प्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञा यशोलक्ष्मीः
श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मी श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता
श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते प्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता
शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शोललक्ष्मीः श्रद्धा पुत्रः
सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाधनमोऽस्तु ते आयुप्रज्ञा
प्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुप्रज्ञाय शूललक्ष्मीः श्रद्धा
श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते आयुर्प्रज्ञायशोललक्ष्मीः श्रद्धा पुत्रः सुशीलता